श्रीगुरुभ्यो नमः। हरिः ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं ककाररूपायै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 4 अध्यायं 9 प्रह्लाद नरनारायण। ओं नमः चण्डिकायै। व्यासोवाच कुर्वस्तीर्थविधिं तत्र हिरण्यकशिपो सुतः न्यक्रोधं सुमहच्छायम् अपश्यत् पुरतस्तदा ददर्श प्राणान् नानाजातीयकांस्तदा कृत्रपक्षयुतां चिलादौ तान् महोज्ज्वलान् चिन्तयामास मनसा कल्ये मे विशिखास्त्विह ऋषीणाम् आश्रमे पुण्ये तीर्थे परमपावने एवं चिन्तयदानेन कृष्णाजिनधरौ मुनि समुन्न जटाभारौ दृष्टौ धर्मसुतौ तदा तयोरग्रे धृते शुभ्रे धनुषी लक्षणान्विते शार्ङ्गमा जगवञ्चैव तथा क्षय्यौ महेषु ध्यानस्थौ तौ महाभागौ नरनारायणावृषि दृष्ट्वा धर्मसुतौ तत्र दैत्यानामधिपस्तदा क्रोधरक्षेण स्तौ तु प्रोवासुरपालकः किं भवद्भ्यां समारब्धो तम्भो धर्मविनाशनः न श्रुतं नैव दृष्टं हि संसारेऽस्मिन् कदापि हि तपसश्चरणं तीव्रं तथा चापस्य धारणं विराधोऽयं युगे साध्ये कथं युक्तं कलिप्रियं व्यासोवाच इति तस्य वच श्रुत्वा नरः प्रोवाच भारत का ते चिन्तात्र दैतेन्द्र वृथा तपसि चावयोः सामर्थ्ये सति सत् यत्कुर्यात् तत्सम्पद्येत तस्य हि आवां कार्यद्वये मन्द समर्थौ लोकविश्रुतौ युद्धे तपसि सामर्थ्यं त्वं पुनः किं करिष्यसि गच्छ मार्गे यथा कामं कस्मादत्र विकत्तसे ब्रह्मतेजो दुराराध्यं न त्वं वेद विमोहितः विप्रचर्चा न कर्तव्या प्राणिभिः सुखमीप्सिभुः प्रह्लादोवाच तापसो मन्दबुद्धिस्थो मृषा वां गर्वमोहितो मयि तिष्ठति दैतेन्द्रे धर्म न युक्तमेतत्तीर्थेऽस्मिन् न धर्माचरणं पुनः का शक्तिस्तव युक्त युद्धेऽस्ति दर्शयात्यतपोधन व्यासोवाच तथा कर्ण्यवचस्तस्य नरस्तं प्रत्युवाचः युद्धस्वाद्य मया सार्धं यदि ते मदिदृशी ते स्फोटयिष्यामि मूर्धानमसुरातम व्यासोवाच तान् निशम्य वचस्तस्य दैतेन्द्रकुपितस्तदा प्रह्लादो बलवानत्र प्रतिज्ञामारुरोहसः येन केनाप्युपायेन जेष्यामि ता उपावपि नरनारायणौ दान्ता वृषीतपय समन्वितौ व्यासोवाच तान् दैत्यराजतपनीयपुङ्गैः चिच्छेदबाणैः तरसा समेद्य समीक्ष्य छिन्नां च नरस्वसृष्टा नन्यान् मुमोचाशुरुषान्वितो वै दैत्यातिपस्तानपि तीव्रवेगैः चित्वा जगानो रसितं मुनीन्द्रं नरोपितं पञ्चाभिराशुकैश्च क्रुद्धोहनदैत्यत्पतिं बाहुदेशे सोऽसेन्द्र सुरा तत्र तयोर्हि युद्धं द्रष्टुं विमानै गगनस्थिताश्च नरस्य वीर्यं युधि संस्थितस्य ते तुष्टु वै दैत्यपदे च भूयः ववर्ष दैत्याधिपाततापः शिलीमुखानम्बुधरो यतापः
बभूव युद्धं तुमुलं तयोस्तु जयेशिनो पार्थिवदेवदैत्ययोः ववर्षुराकाशपते स्थितास्ते पुष्पाणि दिव्यानि प्रकृतचित्ताः चुकोपदैत्याधिपतिर्हरौ स मुमोच बाणानतितीव्रवेगान् चिच्छेदतान् धर्मसुतस्सु तीक्ष्णैः धनुर्विमुक्तैः विशिखैस्तदाशु ततो नारायणं बाणैः प्रह्लादश्चातिकर्षितैः ववर्षसु स्थितं वीरं धर्मपुत्रं सनातनं नारायणोऽपि तं वेगान्मुक्तैः बाणैः शिलाशितैः तुतोदातीव पुरतो दैत्यानामधिपं स्थितं सन्निपातोऽम्बरे तत्र दिदृक्षूणां बभूवः देवानां दानवानां च कुर्वतां जयघोषणम् उभयोर्शरवर्षेण चादिते गगने तदा दिवापि रात्रिसदृशं बभूव तिमिरं महत् ऊचुः परस्परं देवा दैत्या चातीव विस्मिताः दृष्टपूर्वं युद्धं वै वर्ततेऽद्य सुदारुणं देवर्षयोऽथ गन्धर्वा यक्षकिन्नरपन्नगाः विद्यातराचारणाच्च विस्मयं परमं ययुग नारदपर्वतश्च प्रेक्षणार्थं स्थितौ मुनि नारदपर्वतं प्रागनेदृशं चाभवत्पुरा तारकासुरयुद्धं च तथा वृद्रासुरस्य च मधुकैटभयोर्युद्धं हरिणा चेदृशं कृतं प्रह्लाद करोति सदृशं युद्धं सिद्धेनाद्भुतकर्मणा व्यासोवाच दिने दिने तथा रात्रौ कृत्वा पुनः पुनः चक्रतुः परमं युद्धं तौ तदा दैत्यतापसौ नारायणस्तु चिच्छेद प्रह्लादस्य शरासनं तरसैकेन बाणेन स चान्यद्धनुराधते नारायणस्तु तरसा मुक्त्वान्यञ्च शिलीमुखं तदैव मध्यतश्चापं चिच्छेद लघुहस्तकः छिन्नं छिन्नं पुनर्दैत्यो धनुरन्यत् समादते नारायणस्तु चिच्छेद विशिखैराशुकोपितः छिन्ने धनुषि दैत्येन्द्र परिगं तु समादते जगानधर्मजं सूर्णं बाहोर्बध्येति कोपरः चिच्छेद परिगं घोरं दशभिस्तममाताडयत् गदामादाय दैतेन्द्र सर्वाय समयें दृढं जानुदेशे जगानाशु देवं नारायणं मृषा गदया चाभिगिरिवत् संस्थितः स्थिरमानसः धर्मपुत्रोऽति बलवान् मुमोचाशु शिलीमुखान् गदां चिच्छेद भगवांस् तदा दैत्यपतेर्दृढां विस्मयं परमं जग्मुः प्रेक्षका गगने स्थिताः स तु शक्तिं समादाय प्रह्लादपरवीरः चिक्षेपतरसा क्रुद्धो फलान् नारायणो रसीतामापदन्तीं संवीक्ष्य बाणेनैकेन लीलया सप्तदा कृतौ जातं विस्मयदं राजन् सर्वेषां तत्र चाश्रमे तदा जगाम तरसा पीतवासाश्चतुर्भुजः प्रह्लादस्याश्रमं तत्र जगाम च गदाधरः चतुर्भुजो रमाकान्तो रथाङ्गदपद्मपृत् दृष्ट्वा तमागतं तत्र हिरण्यकशिपो सुदः प्रणम्य परया भक्त्या प्राञ्जलिप्रत्युवाचः प्रह्लादोवाच देवदेव जगन्नाथ भक्तवत्सल माधव कथं न जितवानाथाम् अवाहमे एतौ तपस्विनौ संग्रामत्तु मया देव कृतपूर्णं शतं समाह सुराणां न जितौ कस्मादिति मे विस्मयो महान् विष्णुरुवाच सिद्ध नाभ्यां कुरु विरोधं त्वं तापसाभ्यां महामते व्यासोवाच इत्याज्ञप्तो दैत्यराजौ निर्ययावसुरैः सह नरनारायणौ भूयः तपोयुक्तौ बभूवतुः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां चतुर्थस्कन्धे प्रह्लाद नारायणयोर्युद्धे विष्णोरागमनवर्णनं नाम नवमोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।